नो गतव्यदः सर्वारम्भपरित्यागी यो मन्दः समे प्रियः यो न इष्यति न द्वेष्टि न चोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यश्च मे प्रियः समस्यत्रौ च मित्रे च तदा मानावमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गा विवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो यो न केनचित् अनिकेतः स्थिरमतिः भक्तिमान्ये प्रियो नरः हेतुधर्यामृतमिदं यदोक्तं पर्युपासते श्रद्धदानामत्परमा भक्तास्ते जीव मे प्रियः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीमद्संवादे कामाध्यायः।